नमो नमः। सुस्वागतं सुस्वागतं। मुंबई विद्यापीठस्य संस्कृतविभागेन तथा च ऋतायनम् इति संस्थया आयोजितम् अस्ति संस्कृतदिनम्। इदं तु संस्कृतविभागस्य हीरकमहोत्सवस्य वर्षमस्ति। अस्माकं कृते अभिमानास्पदा इयं वार्ता। अहं पुनरेकवारम् अस्मिन् कार्यक्रमे सर्वेषां स्वागतं व्याहरामि। अहं सर्वान् मान्यवरान् निवेदयामि यत् भवन्तः सर्वे कृपया रङ्गमञ्चे आगत्य आसनग्रहणं करोतु। डॉक्टर मल्हार कुलकर्णी महोदयः अस्माकं प्रमुखातिथिः अस्ति। डॉक्टर शकुन्तला गावडे महोदया अस्माकं विभागस्य प्रमुखा तथा सहाय्यका प्राध्यापिका। डॉक्टर माधवी नरसाळे महोदया अस्माकं विभागस्य सहयोगी प्राध्यापिका तथा च डॉक्टर सुचित्रा ताजणे महोदया अस्माकं विभागस्य सहयोगी प्राध्यापिका। धन्यवादाः। सरस्वती विद्यायाः देवता अस्ति, अतः तस्याः स्मरणं कार्यक्रमस्य प्रारम्भे करणीयम् उचितं खलु एव। अहं संस्कृतविभागस्य संशोधन सहायिका डॉक्टर मेधा देशपांडे महोदयां सरस्वती स्तवनार्थम् आह्वयामि। श्रीमच्छङ्कर देशिकेन्द्र भगवत् सम्पूजितामुत्तमा लक्ष्म्यादित्रितयान्वितां सुखमयीं श्रीचक्रयन्त्रस्थितां विश्वोत्पत्तिलयस्थितिं विदधती राजेश्वरी शृङ्गेरीपुरवासिनीं भगवतीं श्रीशारदाम्बां भजे। रविरुद्रपितामह विष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगम्। द्वैताद्वैतमतानुयाय्यभिमतां विद्वद्वरैर्वन्दितां सर्वैर्दर्शनसङ्ग्रहैर्विरचिता ख्यातः कणन्नूपुरां मोहध्वान्तविनाशिनीं कलिमला प्रध्वंसिनीं तारिणीं शृङ्गेरीपुरवासिनीं भगवतीं श्रीशारदाम्बां भजे। कनकाब्जविभूषितभूतिभवं भवभावविभाषित भिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वतीपादयुगम्। भवसागरभञ्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वतीपादयुगम्। वेदोद्यानविहारिणीम् उपनिषत् तत्त्वार्थसंरक्षिणीं नानाशास्त्रकलापिनीं मुख
प्रभाशोभिनीं तुङ्गातीरसमुल्लसत्वनभुवां सौन्दर्यमास्वादिनीं शृङ्गेरीपुरवासिनीं भगवतीं श्रीशारदाम्बां भजे सुरमौलिकमणिद्युतिशुभ्रकरं विषयादिमहाभय वर्महरं निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वती पादयुगम् शृङ्गेरीपुरवासिनीं भगवतीं श्रीशारदाम्बां भजे श्रीशारदाम्बां भजे श्रीशारदाम्बां भजे धन्यवादाः मेधामहोदये, बहु उत्तमम्। अधुना दीपप्रज्वलनं कृत्वा अस्य कार्यक्रमस्य औपचारिकम् उद्घाटनार्थम् अहं सर्वान् मान्यवरान् प्रार्थयामि। धन्यवादाः। अधुना स्वागतपरं भाषणार्थं तथा च विभागस्य वार्षिकवृत्तान्तपठनार्थं विभागप्रमुखां मान्यां डॉक्टर शकुन्तला महोदयाम् अहम् आह्वयामि। नमो नमः। शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। स्वागतम्। अयि मान्याः अतिथिपदम् अलङ्कुर्वाणाः आदरणीयाः प्राध्यापक मल्हारकुलकर्णी महाभागाः, अभ्यागताः विद्वद्वरेण्याः, प्रियाः छात्राः, विभागस्य प्राध्यापकाः, संस्कृतानुरागिणः, सुहृदः, सर्वे श्रोतारः च सर्वेभ्यः
समुपस्थितेभ्यः भूयांसि नमांसि। संस्कृतदिनसमारोहे समुपस्थितेभ्यः सर्वेभ्यः हार्दं स्वागतं व्याहरामि। प्रमुदितं मे मनः सर्वेभ्यः स्वागतं व्याहर्तुं। संस्कृतदिनं नाम संस्कृतानुरागिणां कृते आनन्दस्य विषयः खलु। संस्कृतविभागेन संस्कृतदिनस्य आयोजनं प्रतिवर्षं क्रियते, अपि तु एषः वर्षः विशेषः। एतं वर्षं षष्ट्यब्दिपूर्तिः नाम हिरकमहोत्सवरूपेण वयं सभाजयामः। परम आदरणीयाः विद्वद्वरेण्यः श्रेष्ठवैयाकरणाः डॉक्टर मल्हार कुलकर्णी महोदयाः कार्यक्रमस्य प्रमुखातिथिपदम् अलङ्कुर्वन्ति। महोदयैः अस्माकं निमन्त्रणं सपदि एव स्वीकृतं, तस्मात् वयं कार्तज्ञं प्रकटीकुर्मः। अनुगृह्णीताः वयं सर्वे। अत्र भवद्भ्यः मम सादरं प्रणामाः, तथा च संस्कृतविभागतः ऋतायनतः हार्दं स्वागतम्। अत्र समुपस्थितेभ्यः सर्वेभ्यः प्राध्यापकेभ्यः छात्रेभ्यः तथा च संस्कृतानुरागिभ्यः हार्दं स्वागतम्। कार्यक्रमे समागतानां गुणवद्भ्यः छात्रेभ्यः हार्दम् अभिनन्दनं, पुनरपि स्वागतम्। अधुना संस्कृतविभागस्य वृत्तं प्रस्तौमि। संस्कृतविभागस्य वृक्षः क्रिस्ताब्दस्य 19तमे त्रिषष्ट्यधिकसंवत्सरे प्रादुर्भवत्। डॉक्टर वेलणकर, डॉक्टर मायणकर, डॉक्टर सदाशिव डांगे, डॉक्टर सिंधू डांगे, डॉक्टर अलका बाकरे, डॉक्टर उमा वैद्य, डॉक्टर गौरी माहुलीकर एते ऋषिवराः इव विद्वांसः विदुषः च संस्कृतविभागप्रमुखपदस्य पदं भूषितवन्तः। सर्वेषां भूरिश्रमेण संस्कृतविभागस्य बहुशाखाः वृक्षः कुसुमफलान्वितश्च। गतवर्षं संस्कृतविभागेन ऋतायनसंस्थया सह प्राध्यापक सदाशिव डांगे जन्मशताब्दिमहोत्सवनिमित्तेन नानाविधव्याख्यानशृङ्खलाणाम् आयोजनं कृतं। प्राध्यापक सदाशिव डांगे महोदयानां भारतविद्यायां योगदानम् एतेन चर्चासत्रेण डांगे जन्मशताब्दिवर्षस्य समापनं जातं। नानाविधैः शैक्षणिककार्यक्रमैः एतं वर्षं विभागस्य षष्ट्यब्दिपूर्तिं सभाजयामः। हिरकमहोत्सवस्य उद्घाटनं गौरी माहुलीकर महोदयायाः हस्ताभ्याम् अजायत। जानेवारी मासे संशोधनपद्धतिम् अनुसृत्य आयोजितया कार्यशालया हिरकमहोत्सवस्य प्रारम्भः अभवत्। तस्मिन्नेव दिवसे हिरकमहोत्सवस्य बोधचिह्नमपि प्रकाशितम्। इण्डिक् अकाडेमी संस्थया सह संस्कृतविभागेन संशोधनप्रणालीम् अनुसृत्य एकस्य संवादात्मकसत्रस्य आयोजनं कृतम्। An instructive and interactive session on research methodology and writing skills. डॉक्टर गौरी माहुलीकर महोदयया एतस्मिन् सत्रे भारतीयसंशोधनपद्धतिविषये विवेचनं कृतं। सत्रमेतत् संशोधनछात्राणां कृते तथा च लेखकानां कृते उपकारं सिद्धम्। संस्कृतं जनाय इति विभागस्य बोधवाक्यं तमेव अनुसरन् संस्कृतभाषायाः प्रचाराय प्रसाराय च KG to PG इति न्यायेन संस्कृतविभागः ऋतायनसंस्था तथा च इंडियन एजुकेशन सोसाइटी संस्थायाः संस्कृतकेन्द्रं मिलित्वा कथाकथनस्पर्धायाः आयोजनं प्रतिवर्षं करोति। एतस्मिन् वर्षे एषा स्पर्धा श्रावणमासस्य पौर्णिमायाम् एव अभवत्। 400 छात्रैः स्पर्धायाः कृते पञ्जीकरणं कृतम्। हिरकमहोत्सववर्षे नैकैः विद्वज्जनैः नानाविधविषयेषु व्याख्यानानि ग्रथितानि। ऋषिहुड् विद्यापीठस्य अधिष्ठाता सम्पदानन्दमिश्रमहोदयः संस्कृतस्य मन्त्रं तन्त्रं च दट् इस् म्याजिक् एण्ड् लाजिक् आफ् संस्कृत विषयम् अधिकृत्य व्याख्यानं दत्तवान्। संस्कृतभाषाध्ययनस्य लाभाः कथं शास्त्राधारिताः एतस्य सुष्ठु विवेचनं महोदयेन स्वव्याख्याने कृतम्। शोधावरी संशोधनपत्रिकायाः सहाय्येन संस्कृतविभागेन प्राध्यापक राधावल्लभत्रिपाठी महोदयस्य प्राचीनभारतीयविदुषः इति व्याख्यानम् आयोजितम्।
प्राचीनकालाद् आरभ्य आधुनिककालपर्यन्तं संस्कृतसाहित्ये विदुषीणां विद्यमानं चित्रणं महोदयेन प्रस्तुतम्। हस्तलिखितशास्त्रे संशोधनस्य तथा च उपजीविकायाः अवकाशाः, दट् इस् रिसर्च् एण्ड् करियर् अपर्चुनिटीस् इन् मैन्युस्क्रिप्टालजि, एतस्य विषयस्य उपरि प्राध्यापक सिद्धार्थवाकणकरः महोदयः व्याख्यानं दत्तवान्। संस्कृतविभागेन शोधावरी पत्रिकया सह मिलित्वा श्री श्री आनन्दमूर्तीणां साहित्ये नवमानवतावादः एतं विषयम् अनुसृत्य राष्ट्रीयचर्चासत्रस्य आयोजनं मार्च् मासे कृतमासीत्। संस्कृतविभागेन प्रभातसङ्गीतस्य साङ्गीतिकं मूल्यं च एतं विषयम् अनुसृत्य राष्ट्रीयचर्चासत्रमेकं सङ्गीतविभागेन सह आगस्ट् मासे आयोजितम्। मुम्बैविद्यापीठस्य संस्कृतविभागः योगसिद्धान्तः तथा च अभ्यासः इति विषयस्य उपरि आन्तरराष्ट्रीयचर्चासत्रम् आयोजितवान्। कविकुलगुरु कालिदास संस्कृतविद्यापीठस्य पूर्वकुलगुरु मधुसूदनपेन्ना महोदयस्य उद्घाटनभाषणेन चर्चासत्रस्य प्रारम्भः जातः। गणेशराव महाभागेन बीजभाषणं प्रस्तुतं। डॉक्टर मिकी मेहता विशेषातिथिरूपेण चर्चासत्रस्य उद्घाटनसत्रे उक्तवान्। क्रिस्टोफर् न्यूपोर्ट् विद्यापीठतः ग्राहम् श्वैग् महोदयः एतस्मिन् चर्चासत्रे योगसूत्रम् अनुसृत्य विशेषव्याख्यानं दत्तवान्। डॉक्टर उमा वैद्यमहोदयायाः भाषणेन चर्चासत्रस्य समापनकार्यक्रमः सञ्जातः। स्थल अभ्यासान्तर्गतः छात्रेभ्यः अहमदाबाद् पर्यटनस्य आयोजनम् अस्माभिः कृतं। तत्र गत्वा अहमदाबाद्, लोथल्, मोढेरा, अड्लज् की वाव्, साबर्मती एतेषां स्थलानां प्राचीनकलास्थापत्यदृष्ट्या अवलोकनं विद्यार्थिभिः कृतं। तथा च LD इन्स्टिट्यूट् कोबा ग्रन्थालययोः हस्तलिखितानां संरक्षणविषये ज्ञानम् अधिगृहीतम्। विभागे हस्तलिखितशास्त्रविषये पदविका अभ्यासक्रमः प्रचलति। हस्तलिखितशास्त्रस्य छात्राः नाशिकनगरम् अभ्यासपर्यटनार्थं गतवन्तः। तत्र गत्वा जयन्तगायधनी महोदयस्य हस्तलिखितसङ्ग्रहं सर्वे दृष्टवन्तः। तदनन्तरं सर्वैः प्राचीनमन्दिराणाम् ऐतिहासिकस्थलानां च दर्शनं कृतं। विभागस्य प्राध्यापकाः संस्कृतभाषायाः अध्यापन संशोधनकार्ये निमग्नाः। विभागस्य सहयोगी प्राध्यापिकया माधवी नरसाळे महोदयया सम्पादितं स्मृतिविषयकं पुस्तकं राष्ट्रीयपुनरुत्थानविद्यापीठेन प्रकाशितम्। इण्डोलाजिकल् इति तस्याः पुस्तकं ग्रन्थालयतः प्रकाशितं। शेमारुसंस्थायाः कृते एकस्मिन् प्रकल्पे सा प्रमुखसंशोधिकारूपेण कार्यं करोति। अरुणचन्द्रपाठकमहोदयेन सह गोदावरी प्रकल्पे अपि तस्याः कार्यं प्रचलति। ग्राफिक् इण्डिया कृते सा विषयतज्ञरूपेण कार्यं करोति। डॉक्टर शकुन्तला गावडे लिखितं नरेटिव् एनालिसिस् आफ् भागवतपुराण इति पुस्तकं देव पब्लिशर्स् न्यू दिल्लीतः प्रकाशितं। मुम्बादेव्याः आदर्शसंस्कृतमहाविद्यालयेन आयोजितायां ध्वनिसिद्धान्तविषयका कार्यशालायां सा निमन्त्रिता आसीत्। रुय्या महाविद्यालये संस्कृतदिनस्य प्रमुखातिथिपदं सा भूषितवती। वैष्णववेदान्तम् अधिकृत्य आयोजिते आन्तरराष्ट्रीये चर्चासत्रे जवाहरलाल् नेहरू विद्यापीठे सा शोधपत्रं प्रस्तुतवती। 18 विश्वसंस्कृतसम्मेलने डॉक्टर माधवी नरसाळे तथा डॉक्टर शकुन्तला गावडे एते संशोधनपत्रे प्रस्तुतवत्यौ। विभागस्य सहयोगी प्राध्यापिका सुचित्रा ताजणे महोदया अपि चर्चासत्रेषु सहभागं गृहीतवती तथा च शोधपत्राणि प्रकाशितवती। विभागस्य छात्राः अपि संस्कृतभाषाध्ययने संशोधने च सुष्ठु रताः। अस्माकं विद्यार्थिनी कनक दोन्दे सपमहाविद्यालयेन आयोजिते बालसाहित्यविषयके राज्यस्तरीयचर्चासत्रे प्रथमं क्रमाङ्कं सम्पादितवती। तथा च अन्ये अपि छात्राः सन्ति। राजेश भयानी, प्रगति साने, अनिता लश्कारे, वनिता साबळे, अपेक्षा टेम्बे, प्रियांक गाला एते पदव्युत्तर अभ्यासक्रमस्य विद्यार्थिनः। तथा च राधिका देशपाण्डे, हेतल पाञ्चाळ, प्रसाद धुरी, कनकवल्ली,
राष्ट्रीय आन्तरराष्ट्रीय चर्चासत्रेषु शोधपत्राणि प्रस्तुतवन्तः। ते सर्वे प्रशंसार्हाः। संस्कृतविभागस्य कृते परममोदस्य तथा च अभिमानस्य विषयः यत् विभागात् उत्तीर्णाः छात्राः अपि उज्ज्वलं यशः प्राप्नोति। सर्वेषां हार्दम् अभिनन्दनम्। हर्षं जायते मे मनसि उद्घोषयितुं यत् संस्कृतविभागेन षष्ट्यब्दिपूर्तिम् अनुलक्ष्य नूतनाः अभ्यासक्रमाः पदव्युत्तरपदविका अभ्यासक्रमाः साधिताः। तेषां प्रवेशप्रक्रिया अपि सञ्जाता। भगवद्गीतायां पदविका तथा च योगशास्त्रम् अर्थशास्त्रम् आर्षमहाकाव्यपुराणम् अभिजातसंस्कृतसाहित्यम् इत्यादिषु विषयेषु पदव्युत्तर अभ्यासक्रमाः एतस्मात् वर्षात् प्रारब्धाः। छात्राणामपि अनुत्तमः प्रतिसादः लब्धः। I am extremely happy to announce that Department of Sanskrit has started Diploma in Bhagavad Gita and specialized master's courses in Arthashastra, Yoga Shastra, Epics and Puranas and Classical Sanskrit Literature. All master's courses are aligned with New Education Policy 2020. We have received good response for all courses, and I hope that like this Sanskrit Bhavan will resonate with many more students joining different courses. षष्ट्यब्दि पूर्ति हिरक महोत्सवम् अनुलक्ष्य श्रावणपूर्णिमायाः नाम विश्वसंस्कृतदिनस्य औचित्यं साधयित्वा भारतीयज्ञानपरम्परा इति विषये षष्टिव्याख्यानानां मालिका संस्कृतविभागेन यूट्यूब् माध्यमेन प्रचलिता। तस्य उद्घाटनव्याख्यानं डॉक्टर गौरी माहुलीकर महोदया भारतीयज्ञानपरम्परा तथा च नूतना शिक्षणप्रणाली विषये दत्तवती। प्रख्यातः आधुनिकसंस्कृतकवि हर्षदेवमाधवस्य साक्षात्कारः अपि प्रकाशितः। विभागस्य पूर्वविभागप्रमुखाः प्राध्यापकाः संशोधनछात्राः तथा च विभागेन संलग्नाः विद्वज्जनाः एतस्यां व्याख्यानमालायां भारतीयज्ञानपरम्परा विषये अवबोधनं करिष्यन्ति। Department of Sanskrit has started a series of 60 lectures on IKS, that is Indian Knowledge Systems, from World Sanskrit Day. The inaugural lecture was given by Dr. Gauri Mahulikar on the topic IKS in the light of NEP, which was well received by different scholars and our students. Different stalwarts in the field will unfold various dimensions of Indian knowledge systems. So far, 10 sessions have been published on various topics like Brihadaranyaka Upanishad, a work of everlasting relevant philosophy, fundamentals of Indian iconography, ancient research methods in Ayurveda, plant mutagenesis in ancient India, transformative practices in Patanjala Yoga Darshana, Vedic Kalpa Sutra and its relevance, science of Varnas, and Hastalikhiteshu Prapyamanaha, Kutankana Paddhataya, etc. And many more are yet to come. Do subscribe to our YouTube channel Sanskrit Bhavan 60 for further updates. Again, I am happy to announce that we have also launched customized bookmarks on various themes of Sanskrit language. So do have a look on the desk which is behind after the program. So Bahuvistarat Aduna Viramami शतशतकोटि शरत्पर्यन्तं प्रवहतात् संस्कृत मन्दाकिनी इति मङ्गलकामनां कृत्वा विरमामि। धन्यवादाः। पुनरपि स्वागतम्। धन्यवादाः। प्रमुखातिथेः भाषणं श्रोतुं वयं सर्वे उत्सुकाः। अद्य कार्यक्रमस्य प्रमुखातिथिपदं भूषयन्ति माननीयः डॉक्टर मल्हार कुलकर्णी महोदयः। प्रमुखातिथेः परिचयं दातुम् अहं विभागस्य सहयोगी प्राध्यापिकां मान्यां डॉक्टर माधवी नरसाळे महोदयां प्रार्थये। नमो नमः। एषा मम सम्मानना यदहं प्राध्यापक डॉक्टर मल्हार कुलकर्णी महोदयस्य परिचयं ददामि। पाणिनीयव्याकरणस्य प्रगाढं ज्ञानं धारयन् भवान् IIT मुम्बै इति अत्र अध्यापनं गत 25 वर्षेभ्यः करोति।
व्याकरणशास्त्रस्य पारम्परिकी तथैव आधुनिकी पद्धतिभ्याम् अत्र भवान् अध्ययनं कृतम्। अत्र भवान् पण्डित वामन शास्त्री भागवतानां तथैव डॉक्टर SD जोशी महोदयानां शिष्यः। गत 20 वर्षेभ्यः अत्र भवान् निष्कारणवृत्त्या व्याकरणस्य अध्यापनम् ऑनलाइन तथैव ऑफलाइन पद्धतिभ्यां कुर्वन् अस्ति। प्राध्यापक पुष्पक भट्टाचार्येण सह अत्र भवता संस्कृत वर्ड नेट एषः ऑनलाइन थिसोरा विनिर्मितः। अस्य संयोगः 10 आधुनिकभाषाभिः सह अस्ति। भाषाभ्यासस्य कृते शब्दमित्रे नैके डिजिटल टूल्स् सन्ति यस्य उपयोगः पाठशालायां तथैव अन्यत्र भवितुं शक्यते। ऑस्ट्रेलियन नेशनल यूनिवर्सिटी आयोज्यमाने विश्वसंस्कृतपरिषदि व्याकरणविभागस्य निमन्त्रकपदम् अत्र भवता विभूषितम्। अध्ययन अध्यापन संशोधनेषु निमग्नः अत्र भवान् गीर्वाणवाण्यां शास्त्रग्रन्थस्य रचनां लीलया कुर्वन् अस्ति। अत्र भवतः शास्त्रे तथैव साहित्ये भूरि योगदानं समुल्लक्ष्य IIT मुम्बै मध्ये प्राध्यापकपदस्य विशिष्टं स्थानं स्थापितम् आसीत्। तन्नाम सुमति तथैव आत्मारां कोतवाल संस्कृत आचार्य अध्यासनम्। अत्र भवान् अस्य अध्यासनम् अधुना अलङ्करोति। In the Diamond Jubilee year of the department, we are extremely glad to have such a luminary amongst us to inspire you students. Sir, I am indeed grateful to you for accepting our invitation. Another facet to his personality, I am specially turning into English so that all of you can understand, is that his love for cricket and cricket commentaries. And those commentaries are in Sanskrit. So I had been a witness to one such a program. So that is an unknown facet which I am actually sharing with you students. So with this information and warm welcome to Professor Dr. Malhar Kulkarni sir, I end my introduction over here. Thank you. धन्यवाद. मी सरांना विनंती करते की त्यांनी आपलं भाषण सुरू करावं. विश्वेशं सच्चिदानंदं वंदेहं योखिलं जगत् चरीकर्ति बरीभर्ति संजरीहर्ति लीलया. विश्वेशं सच्चिदानंदं वंदेहं योखिलं जगत् चरीकर्ति बरीभर्ति संजरीहर्ति लीलया. मुंबई विश्वविद्यालयस्य ऐषमः म्हणजे या वर्षी बरं का, ऐषमः अव्यय ऐषमः योऽयं संस्कृतदिनस्य समारोहः. अस्मिन् समारोहे अत्र युष्माभिः सह सम्भाषणं कुर्वतः मम चेतः अत्यन्तम् आनन्दम् अनुभवति. यतोहि संस्कृतस्य विभागोऽयं सर्वेपि यूयं संस्कृत अनुरागिणः संस्कृतप्रेमिणः युष्माकं पुरः संस्कृतस्य विषये संस्कृतमाध्यमेन किमपि वक्तव्यम् इति सत्यं कश्चन विरलः अवसरः एतादृशः केनचन लब्धः स्यात्. युष्माकं संस्कृताध्ययने यः उत्साहः, सः उत्साहः
अत्यन्तम् अस्माकम् उत्साहवर्धकः। उत्साहः एव सर्वेषां संकल्पसिद्धीनां बीजं कारणं प्रमुखं वर्तते। अतः एतादृश उत्साहस्य अग्रे रूपान्तरम्, अग्रे परिवर्तनं शास्त्राध्ययनेषु अन्येषु च क्रियाकलापेषु भवन्तः कुर्युः इति काचन अभ्यर्थना मम वर्तते, यां प्रथमम् एव अहम् अत्र भवतां समेषां चरणेषु करोमि। एतदर्थम् एतदुत्साहसंवर्धनार्थम् आधुनिके काले नैकानि साधनानि समुपलब्धानि। विशिष्य नैके कार्यक्रमाः, नैके पाठ्यक्रमाः सर्वत्र समुपलभ्यन्ते। डिजिटल माध्यमे अपि तत्र बहूनि संसाधनानि दरीदृश्यन्ते। बहूनि संसाधनानि प्राप्तुम्, अभ्यस्तुं, द्रष्टुं च अयमेव समुत्पन्नः कालः। एवञ्च अस्मिन् काले जनाः विशेषतः ये युवानः ते तावत् लेखनादिकमपि भिन्नेन माध्यमेन कुर्वन्ति। यथा वाट्सएप सन्देशेषु एकं रोमन् चिह्नं वि इति केनचन कृतं, तदनन्तरं संख्या 4 इति चिह्नम् उट्टङ्कितं। कश्चन प्रतिपादयति अयं शब्दः V4, अयं शब्दः अस्ति विचार इति, विचार। एवं युवानः व्यवहरन्ति। एतादृशी भाषायाः विषये तेषां रुचिः, नवीनं नवीनं किमपि कुर्वन्ति, नवीनां भाषां जनयन्ति, नवीनां चिह्नपद्धतिं जनयन्ति। ये सङ्गणकविद्वांसः ते तावत् एतादृश्याः भाषायाः अध्ययनं यदा कुर्वन्ति तदा कोड मिक्सिंग इति शब्देन ते व्यवहारं कुर्वन्ति, अध्ययनं च कुर्वन्ति। एवञ्च एतादृशी या भाषा सा तावत् नवीना। एतादृशी भाषा संस्कृत अध्ययने नास्ति। संस्कृत अध्ययनेन यस्माकं संस्कृतस्य ज्ञानं, भाषायाः बोधः विवर्धितो भवति, स च विवर्धितो भूयात् इत्येव तत्र अध्ययनप्रयोजनं वर्तते। एवञ्च संस्कृताध्ययनेन विशिष्य तत्र छात्रस्य
बुद्ध्यैक्यं भवति इति अस्माकं व्याकरणशास्त्रीयपरम्परा कथयति। एवञ्च बुद्ध्यैक्यं संस्कृतशास्त्राणाम् अध्ययनस्य प्रमुखं प्रयोजनं। तच्च सर्वेषां युष्माकं भूयो भूयः भूयात् इत्येव आशास्य, अपि च देव्याः गिरः चरणेषु प्रार्थनां कृत्वा किञ्चित् अग्रे कथयामि। सावधानमनस्कैः युष्माभिः श्रुतं चेत् महान् उपकारः। एवञ्च अयं विभागः 60 वर्षाणि जीवितवान् अस्ति। इतः परं सः नूनं सत्यं 100 समाः जीवेत इति अवश्यम् अस्माकं इच्छा अथवा अस्माकं प्रार्थना वर्तते। तदर्थम् अत्रत्याः ये अध्यापकाः, ये च समर्थाः, ते अत्यन्तं पुरस्करणीयाः, अभिनन्दनीयाः। यथाशक्ति तेषां समर्थनं करणीयं। ते च अग्रे गच्छेयुः, ते च प्रगतिं कुर्युः, ते च सर्वत्र सञ्चारं कुर्युः इत्येतदर्थम्। अपि च अस्य विभागस्य नाम सर्वत्रैव सदा सञ्चरितं भवेत्, सर्वेषां बुद्धौ तथा प्रकटितं भवेत् इत्येतदर्थं विश्वविद्यालयेन अनेन अपि अवश्यमेव काचन भूमिका अत्र ग्राह्या। अस्य विभागस्य ये नवीनाः उपक्रमाः, तेषु उपक्रमेषु छात्राकर्षकत्वम् अवश्यं वर्तते, छात्राकर्षकवत्वम्। एवञ्च छात्राः आकृष्टाः भवन्ति। केचन ग्रन्थाः, केचन विषयाः, कानिचन शास्त्राणि एवं सन्ति यत्र सर्वत्रैव छात्राणां बुद्धिः आकृष्टा भवति। तान् उपलक्ष्य एते पाठ्यक्रमाः अत्र संरचिताः। तेषां लाभः सर्वैः युष्माभिः गृह्यते इति अत्यन्तं प्रमोदास्पदम्। अग्रेपि एतादृशेषु उपक्रमेषु, पाठ्यक्रमेषु एवमेव सर्वे भवन्तः सहभागं ग्रहीष्यन्ति इति विश्वासः वर्तते। एवमेव अग्रेपि छात्राः विभागम् अमुम् आगत्य अत्र च छात्रतां सम्पाद्य पाठ्यक्रमाणां पूर्तिं कृत्वा विद्यां सम्पाद्य अग्रे गच्छेयुः इत्यपि अवश्यम् आशा वर्तते, विश्वासो वर्तते। अस्य विभागस्य माध्यमेन येषां विदुषां, येषां भिन्नदेशस्थानां विदुषां परिचयो भवति युष्माकं, तेषामपि परिचयवृद्धिः अवश्यम् अग्रे यथा भवेत् तदर्थं छात्रैः युष्माभिः अवश्यं यतनीयम्। यतः एतादृश भिन्नदेशसञ्चारं कृत्वैव बुद्धिः परिपक्वतां लभते। एवञ्च
विशिष्य अधुना अस्माकं देशे भिन्नभिन्नेषु IIT संस्थानेषु संस्कृताध्ययनं यथा प्रवर्तते तस्य विषये युष्माभिः छात्रैः अवश्यमेव अध्ययनं कर्तव्यं, तस्य च विषये अवश्यमेव कुतूहलं संरक्षणीयं चेतसि। भिन्नभिन्न उपक्रमाः तत्र तत्र सञ्चाल्यन्ते, येषु सहभागः अवश्यमेव ग्राह्यः। 20 वर्षेभ्यः प्राक् अत्रैव मुम्बैनगरे विद्यमाने IIT परिसरे अस्माकं विभागस्य स्थापना जाता आसीत् 25 संवत्सरेभ्यः प्राक्। अधुना तावत् अस्माकं देशे अन्येष्वपि IIT संस्थानेषु संस्कृत अध्ययनस्य विशेषा व्यवस्था, विशिष्टा काचन व्यवस्था क्रियमाणा दृश्यते। यथा IIT खड़गपुर मध्ये तथा IIT रुड़की मध्ये एवं IIT मद्रास मध्ये, गांधीनगर मध्ये एवं बहुषु संस्थानेषु एतादृशेषु संस्कृताध्ययनस्य विशिष्टा व्यवस्था काचन क्रियमाणा जन्यमाना च अस्माभिः द्रष्टुं शक्यते। तत्र च यद्यत् प्रवर्तते तत् सर्वं समालोच्य परिशील्य अस्माभिः अवश्यम् अस्माकं बुद्धिः विवर्धनीया, तस्याः स्थिरीकरणं च अवश्यम् एव कार्यम्। एवमेव नैकेषु विदेशीयेषु कार्येषु अपि अस्माकं सहभागः अवश्यमेव योजनीयः। एवञ्च योऽयम् अत्र भवतां समुपस्थितानां समेषां चित्तेषु विद्यमानः उत्साहो वर्तते, स उत्साहः यथा शास्त्राध्ययने परिणतः स्यात् तथा अवश्यमेव यत्नः सर्वैः विधेयः। अस्माकं संस्कृतभाषायां विद्यमानानां शास्त्राणाम् अध्ययनम् अस्मिन् मुम्बैनगरे स्थित्वा इतस्ततः वेगेन जवेन गच्छताम् अस्माकं कथं सम्भवः इति प्रश्नः अस्माकं मनस्सु आयात् आगच्छेत्। किन्तु तत्र अवश्यमेव उत्तरमस्ति यत् अधुना एतादृशी काचन बाधा नास्ति। जनाः किं वदन्ति, पूर्वस्मिन् काले पुणेनगरे विशिष्य जीवनं मानवजीवनम् एवमासीत् यत् संस्कृताध्ययनपोषकत्वं तत्र आसीत्। मुम्बैनगरे तथा नास्ति, अतः शास्त्राध्ययनं तथा न सम्भवति इति पूर्वं ते वदन्ति स्म। अधुना पुणेनगरे अपि तादृशी एव समस्या वर्तते, या अस्मिन् नगरे उत अस्मादपि नगरात् अधिका समस्या तत्र वर्तते। किन्तु अस्माकम् अस्मिन् नगरे विद्यमानानां संस्कृत अनुरागिणाम् अयं धर्मो भवति यत् अग्रे गत्वा वयम् एतादृश अग्रिमम् अध्ययनं करिष्यामः। एतद् अध्ययनम् अवश्यं करणीयम्। एवञ्च एतादृश अध्ययनेन संस्कृताध्ययने या गभीरता, सा गभीरता सा च अग्रे गता भवेत्, सा च अवश्यं सर्वैः पूज्यते। यतः सुभाषितेषु
उक्तमस्ति विद्वान् सर्वत्र पूज्यते इति। तत्र विद्वत्त्वम् अस्मासु कथम् आगच्छेत् इत्येतदर्थम् अस्माभिः प्रयत्नो विधेयः। तदर्थं बहूनि साधनानि अधुना समुपलभ्यमानानि, तेषां सर्वेषामपि साक्षात्कारः, तेषां सर्वेषामपि योजना अवश्यं करणीया। अस्य विभागस्य या परम्परा, आचार्यपरम्परा, सापि अत्यन्तं प्रेरणादायिनी वर्तते। अस्मिन् विभागे विद्यमानानाम् आचार्याणां ये अध्ययनविषयाः, तान् दृष्ट्वा अपि प्रेरणा प्राप्यते। पूर्वं वेदाध्ययनं, तदनन्तरम् अन्येषां वेदान्तादिशास्त्राणाम् अध्ययनम्, अलङ्कारादिशास्त्राणाम् अध्ययनं, पुराणानाम् अध्ययनम् इति अत्रत्य विषयाणां काचन महती परम्परा उपलब्धा वर्तते। अधुना भिन्नेषु भिन्नेषु विषयेषु उपलब्धाः ये पाठ्यक्रमाः, ते एतां परम्पराम् अवश्यमेव अधिकसमृद्धां कुर्युः। अपि च एतादृशी या अध्ययनपरम्परा, सा अधिकान् संस्कृतविदुषः निर्मास्यति इत्यपि विश्वासः। अधिकं कथनीयम् अग्रे किमपि नास्ति। पुनः अद्य एतादृशस्य कार्यक्रमस्य निमित्तेन एतस्य विभागस्य पुनर्दर्शनं जातम्। अत्रत्य विदुषां पुनर्दर्शनं सञ्जातं। भवतां सर्वेषां संस्कृतछात्राणां, संस्कृतहितैषिणां च दर्शनं सञ्जातम् इति अत्यन्तं सौभाग्यम् अस्माकम्। एवञ्च इयमेव संस्कृताध्ययनबुद्धिः युष्माकम् एतादृशी एव रक्षिता भवेत्, संवर्धिता भवेत्, सती भवेत्। सती इत्युक्ते विद्यमाना, अग्रे विद्यमाना भवेत्। अत्र निर्दुष्टत्वं भूयात्, अत्र रागो मा भूयात्, अत्र निरागत्वं भूयात् इत्येव आशास्य अस्य विभागस्य ये याः अध्यक्ष्याः, अन्ये च ये अध्यापकाः, तेषां सर्वेषामपि कृतज्ञतां समर्प्य पुनः अत्र भवतां सर्वेषां संस्कृतविदुषां चरणेषु इयमेव प्रार्थना वर्तते, एतादृशम् अग्रे अध्ययनम् अनुवर्तितव्यमिति। इति एतान् शब्दान् अत्र उक्त्वा विरम्यते। अनुगृहीतोऽस्मि। धन्यवादः। उद्बोधकं सरलं सुबोधं भाषणं खलु। अस्माकं संस्कृतदिनस्य अपरं वैशिष्ट्यम् अस्ति पारितोषिकवितरणसमारम्भः। अहं पारितोषिकवितरणसमारम्भस्य निवेदनं कर्तुम् अजय पेण्से महोदयम् आह्वयामि। Thank you, Renuka. Namo Namaha to all. Department of Sanskrit, University of Mumbai
runs various courses to satisfy the academic thirst of the society. Department runs different part-time courses related to Sanskrit, mythology, manuscriptology, Bhakti literature, Prakrit language. Every year, many students register and gain the knowledge of these subjects. To get success, they take all possible efforts. We are rich in students, not only young students, but also students who have achieved a remarkable growth in their own career. They work hard throughout the week in their offices, attend our courses on weekends, and complete them with flying colors in the examination. Department is also engaged in research activities. Department provides PhD course in Sanskrit and helps students make their dreams come true by achieving the highest and prestigious doctorate degree in Sanskrit. Every year, Department of Sanskrit, Rutayan and IAS Sanskrit Kendra organize storytelling competition across many schools in and around Mumbai to mark Sanskrit Day. This helps us to inculcate interest towards Sanskrit in the minds of school students. Winners of the storytelling competition that was arranged this year are present here. Sanskrit Day is one of the occasions for the department to celebrate the success of its students. Now, let's begin the felicitation of all these successful students. First two rankers from each course have been chosen. I request these students to come upon the stage as I announce these names, and please receive the felicitation by our honorable guest. So, PhD students, Dr. Navita Kalelkar. Dr. Navita Kalelkar. Dr. Swati Belsare. Certificate course in Sanskrit, first rank, Vishakha Patil. Certificate course in Sanskrit, second rank, Shirke Sangita. Diploma course in Sanskrit, Bhagavat Swarupa. Diploma course in Sanskrit, second rank, Purandare Anuja. DJ Asif. Advanced Diploma in Sanskrit, Potnis Rashmi. Advanced Diploma in Sanskrit, second rank, Uma Sundar.
PG Diploma in Comparative Mythology, Roy Sutirtho. Second rank, Bali Isha. Bali Isha. Diploma course in manuscriptology, first rank, Gore Vidya. Diploma course in manuscriptology, second rank, Harshali Paure. Diploma course in Bhakti Literature, first rank, Vitthal Kadam. Diploma course in Bhakti Literature, second rank, Sanjeev Doshi. Kathakathan storytelling competition, first rank, Divyanshu Simha. First rank Kathakathan competition, Ananya Wankhede. विशेष पारितोषिक कथाकथन स्पर्धा, ऋतुजा धुमे. Thank you. Thanks a lot. Congratulations to all winners and a big thank you to our honorable guests. I request all prize winners to meet Rekha madam at office. Over to you, Renuka. Thank you. बहुशः धन्यवादाः तथा च पारितोषिका प्राप्ता छात्राणाम् अभिनन्दनानि. संस्कृतदिनस्य कार्यक्रमः विभागस्य छात्राणां सहभागेन विना अपूर्ण एव. विभागे ये छात्राः सन्ति न केवलं संस्कृतं पठन्ति किन्तु विविधकलासु ते पारङ्गताः सन्ति. तैः एव नियोजनं कृतम् अस्ति सांस्कृतिककार्यक्रमस्य. अधुना भवन्तः सर्वे सांस्कृतिककार्यक्रमस्य आस्वादं गृह्णन्तु.